सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. दशकं 31 त्रिविक्रमस्वरूपम्. प्रीत्या दैतस्तवदनुमः प्रेक्षणात् सर्वदाभि त्वामाराध्यन्नजितरचयन् अञ्जलिं सञ्चगात. मत्तः किं ते समभिलषितं विप्रसूनो वदत्वं व्यक्तं भक्तं भवनम् अवनि वापि सर्वं प्रदास्ये. तामक्षीणां बलिगिरम् उपाकर्ण्य कारुण्यपूर्णोऽपि अस्योसेकं शमयितुमना दैत्यवंशं प्रशंसन्. भूमिं पादत्रयपरिमितां प्रार्थयामासि दत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात्. विश्वेषां मां तृपतमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किमु मुने यालप त्वां सदृप्यन्. यस्मादर्भात्पदपरिपूर्त्यक्षमः क्षेपवादान् पन्तञ्चासावगमत् अतधर्होऽपि काढोपशान्त्यै. पादत्रय्यायति न मुदितः विष्टपैर्नापि दुष्येत् युत्युक्तेऽस्मिन् भरत भवते दादुकामे तदोऽयं. दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवापभाषे. मामादेयं हरिरियमिति व्यक्तमेवापभाषे. याचद्येवं यदि स भगवन् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः. विन्ध्यावल्या निजतयितया दत्तपात्याय दुभ्यं चित्रं चित्रं सकलमपि सः प्राप्यद्दोयपूर्वं. निस्सन्देहं तिथिकुलपदौ द्वय्यशेषार्पणं तत् निस्सन्देहं तिथिकुलपदौ द्वय्यशेषार्पणं तत् व्याधन्वाने मुमुषुऋषयः सामराः पुष्पवर्षं. दिव्यं रूपं तव च दधितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदवती हृद्यविश्वाण्डभाण्डं. त्वत्पादाग्रं निजपथगतं पुण्डरीकोद्भवोऽसौ कुण्ठितो यैः असि सद्गुणात् यज्ञलं विश्वलोकान्. हर्षोत्कर्षात् सुबहुरनृते केसरैः उत्सवेऽस्मिन् भेरिं निघ्नन् भुवनमसर जाम्बवान् भक्तिशाली. धावद्दैत्या त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवो भेदैर्भवदनुचरैर्सङ्कता पङ्गमापन्. कालात्मायं वसति पुरतः यत्पश्चात् प्राग्जिदाक्स्मः किं वो युद्धैरिति बलिगिरा देतपातालमापुः. पाशैर्बद्धं पतकपतिना दैत्यमुच्चैरवादीः दार्तीकं दिशममपदं किन्न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् इत्यकम्भं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् अस्वितां प्रह्लादस्तं स्वयमुपगतो मानयन्नस्मि त्वां। दर्भोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः। लोकैस्तेस्तु त्रिदिव विजयी वासव त्वञ्च पश्य। मत्सायुज्यं भज च पुनरिति अन्वगृह्णाः फलिं तं विप्रैः सन्तानिधमगवरः पाहि वातालयेश। विप्रैः सन्तानिधमगवरः पाहि वातालयेश। हरये नमः। गुरुवायूरप्पा चरणं। नारायणाखिल गुरो भगवन् नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायणीयं।